एषा कथा पंचतंत्र कथा पशूनां विषये वर्तते। ये महत्वपूर्णं कथानकं श्रावयन्ति यत् बालकानां प्रौढानां च कृते उपयुक्तं भवति। एतया कथया वयं व्यावहारिकं ज्ञानं प्राप्नुमः। परन्तु एषा कथा कथम् आरब्धा, किं भवन्तः जानन्ति? आगच्छन्तु शृण्मः। प्रश्नस्य उत्तरं ददातु। सविता महोदय, सीमा महोदय, काव्य महोदय, भवत्याः पुटे अपि एवमेव दृश्यते खलु? भवतः अथवा भवत्याः प्रीतिकर वनमृगः कः? ऑप्शन सेलेक्ट कर्तुं शक्यते महोदय। चिनोतु महोदय। आनंद महोदय, कृपया भवान् अपि करोतु। आनंद महोदय, यू कैन आल्सो सेलेक्ट। कूर्मः चिनोमि। अस्तु, अर्थात् अधिकजनाः सिंहः एव इच्छन्ति। अस्तु, अग्रे गच्छामः। पुरा महिलारोप्यं नाम नगरे अमरशक्तिः नाम राजा आसीत्। सः विद्वान् प्रतापी च नृपः आसीत्। तस्य राज्ये सर्वे अपि तं सादरं मन्यन्ते स्म। भवन्तः सर्वे अपि सादरं निवेदयताम्। अस्तु, शीघ्रं वदतु, सादरः इत्युक्ते किम्? सादरः इत्युक्ते कोऽपि अन्म्यूट् कृत्वा वदतु। रिस्पेक्टफुल। प्रतापी शब्दस्य अर्थः कः? वदामि वा? न न, चिनोतु महोदय। अधुना वदतु महोदय। प्रतापी इत्युक्ते? महोदय, प्रतापी इत्युक्ते? अस्तु, अग्रे गच्छामः। किन्तु राज्ञः चिन्तामग्नः आसीत्। तस्य 3 पुत्राः सर्वदा कलहं कुर्वन्ति स्म। पितुः वचनं न शृण्वन्ति स्म। आगच्छन्तु, तस्य राजभवने किं किम् अभवत् इति अधुना पश्यामः। अस्तु, अग्रे गच्छामः। अधुना पश्यामः तस्य प्रथमपुत्रः बहुशक्तिः किं करोति स्म इति। आनंद महोदय, भवतः ऑडियो अनम्यूट करोतु। Yes. अस्तु, मालती महोदय, कृपया यत् लिंक मया प्रेषितमस्ति वाट्साप् मध्ये तत्र अपि गच्छतु। अहो बहुशक्ति, सः तु अहम्मति शौण्डीर च इति प्रतिभाति खलु। अधुना पश्यामः तस्य मध्यमः पुत्रः उग्रशक्ति किं करोति स्म इति।
अहो सः सर्वदा चञ्चलः आसीत् तस्य अध्ययनार्थम् आवश्यकी एकाग्रता एव नास्ति अनन्तशक्ति कनिष्ठपुत्रः एषः अनुजः अपि स्वस्य भ्रातारौ इव विवेकहीनः एव आसीत् एकस्मिन् दिने राजा स्वस्य पुत्रान् आहूतवान् सः सम्भाषणं कर्तुम् ऐच्छत् परन्तु पुत्राः ध्यानं न दत्तवन्तः ते स्वकार्येषु मग्नाः आसन् आम् मंगलेश्वरी महोदय किञ्चित् वक्तुम् इच्छति नो चेत् अहं म्यूट् करिष्यामि कृपया पुनः वदतु पुनः वा अनन्तशक्तिः कनिष्ठपुत्रः एषः अनुजः अपि स्वस्य भ्रातारौ इव विवेकहीनाः आसीत् त्रयः पुत्राः सन्ति खलु अतः अनन्तशक्ति अपि विवेकहीनाः एकस्मिन् दिने राजा स्वस्य पुत्रान् आहूतवान् परन्तु ते ध्यानं न दत्तवन्तः ते स्वकार्येषु मग्नाः आसन् अवगतं वा मंगलेश्वरी महोदय अहं ज्ञातं मया न ज्ञातं किं न अवगतं कोऽपि अन्यः वदतु अन्यजनाः कोऽपि प्रयासं करोतु संस्कृते अवगतं सविता महोदय अवगतवती खलु No, I'm not getting you. Sorry. Audio na You want to know if it's audible? It's audible. परन्तु are you able to understand? Yes, I'm able to understand. सीमा महोदय कृपया मंगलेश्वरी महोदय यत् न अवगतवती एकवारं पुनः प्रयासं कर्तुं शक्नोति वा? I missed the last bit, अतः न कर्तुं शक्यते. अस्तु अहं पुनः एकवारं वदामि मंगलेश्वरी महोदय अमरशक्तिः नाम राजा अस्ति महिलारोप्यनगरे अवगतं वा मंगलेश्वरी महोदय अस्तु मालती महोदय भवती अहं न शृणोमि श्रोतुं न श्रोतुं न शक्यते प्रायशः भवत्याः मोबैल् आडियो इश्यू इति भाति किमर्थम् इत्युक्ते अन्यजनाः श्रोतुं शक्तवन्तः पुनः एकवारं लिंक मध्ये like drop and इदानीं श्रूयते वा मालती महोदय अहं श्रोतुं शक्नोमि भवती मम ध्वनि अपि श्रोतुं शक्नोति खलु मालती महोदय I'm wondering whether she's talking properly now, so I'm wondering whether she can hear or not. I think it might be a mobile or an audio issue at her end. That's what I'm trying to understand. Okay. मंगलेश्वरी महोदय पुनः एकवारं मीटिंग लिंक मध्ये जॉइन कर्तुं प्रयासं करोतु पुनः जॉइन कर ऑडियो अपि एकवारं एनेबल करोतु
अग्रे गच्छामः वा? कोऽपि वदतु। आं महोदय। राजा अतीव चिन्तितः अभवत्। सः अचिन्तयत्, मम पुत्राः कदाचित् ज्येष्ठाः भविष्यन्ति, मम अनन्तरं ते राज्यं करिष्यन्ति, किन्तु तेषां राजनीतिविषये ज्ञानं नास्ति, ते किमपि न पठन्ति। अहं किं करोमि? कथम् अहं तान् शिक्षयामि? अहो दौर्भाग्यम्, एते किमपि पठितुं न इच्छन्ति इति। अमरशक्तिम् उपायः ददातु। सः किं कर्तुं शक्नोति? पुत्रान् गङ्गायां त्यजतां, पुत्रान् वनं प्रेष्यतां, पुत्रान् दण्डः दद्यात्, अथवा किमपि न, मूर्खाः तथैव भविष्यन्ति। किं करणीयम्? अस्तु, केचन जनाः वदन्ति वनं प्रेष्यताम् इति, अधिकजनाः वनम् एव प्रेष्यताम् इति वदन्ति। कः अस्ति पुत्रान् गङ्गायां त्यजताम् इति? पुत्रान् वनं प्रेष्यताम् इति अस्तु वदन्ति। अस्तु महोदय, परन्तु केचन जनाः गङ्गायां त्यजताम् इति अपि वदन्ति। अस्तु, अग्रे गच्छामः। वने एकाकी भूत्वा ते शिक्षा ते पाठं प्राप्तुं अवगच्छन्ति। शक्नुवन्ति। आमाम्, अहमपि अङ्गीकरोमि। परन्तु किम् अभवत् पश्यामः। तस्य मन्त्री अवदत्, हे महाराज, केवलं व्याकरणं पठितुं 12 वर्षाणि आवश्यकानि, तदनन्तरम् अर्थशास्त्रं कामशास्त्रम् अध्ययितुं बहूनि वर्षाणि गमिष्यन्ति इति। मन्त्रिणः अनुसारेण व्याकरणस्य शिक्षा प्राप्तुं कानि वर्षाणि आवश्यकानि? 12 वर्षाणि। 12 वर्षाणि। अत्र आङ्ग्लभाषायां दोषः अस्ति, परन्तु अग्रे गच्छामः वा? एतत् श्रुत्वा राजा अतीव दुःखितः अभवत्। तस्य आशा नष्टा अभवत्। तदा अन्यमन्त्री पुरतः आगत्य अवदत्, महाराज, अत्र विष्णुशर्मा नाम एकः महान् विद्वान् अस्ति। सः नीतिशास्त्रस्य पारङ्गतः अस्ति। वयं तं प्रार्थयामहे इति। तस्य पुत्राणां शिक्षणार्थं कोऽपि अस्ति इति श्रुत्वा राजा अमरशक्तिः त्वरया अन्वेषणम् आरब्धवान्। अधुना पश्यामः विष्णुशर्मा किं कुर्वन् अस्ति इति। विष्णुशर्मा ध्यानं कुर्वन् अस्ति। ध्यानं कुर्वन् अस्ति। यथा मंगलेश्वरी महोदय उक्तवती, परितः संभ्रमः, परन्तु सः तु स्थिरः। सम्यक् खलु? नृपस्य अनुरोधेन विष्णुशर्मा राजसभाम् आगतवान्। राजा तस्मै सर्वं निवेदयति। राजा वदति, मम पुत्रान् पाठयतु, अहं भवते प्रभूतं धनं दास्यामि इति। विष्णुशर्मा अवदत्, हे राजन्, अहं धनं न इच्छामि।
मम वयः 80 वर्षाणि अस्ति, मम धनस्य आवश्यकता नास्ति, मम धनलोभः नास्ति, अहं केवलं तव हिताय कार्यं स्वीकरोमि। अस्तु, राजा महतीं धनराशिं दद्यात्, त्वं किं करिष्यसि? विष्णुशर्मा एवं वदति, परन्तु यदि भवती अथवा भवतः कृते एतादृश स्थितिः अस्ति चेत् त्वं किं करिष्यसि? धनं सन्तोषेण स्वीकरोमि, निःशुल्कं कार्यं न करणीयं वा, अथवा विद्यायै अथवा लोकहिताय कार्यं निःशुल्कः एव उचितं वा, अथवा अधिकं धनं मया याचताम्, अथवा शुल्करूपेण महिलारोप्य राज्यमेव सम्पूर्णं स्वीकरोमि वा? नो, विद्यायै अथवा लोकहिताय कार्यं निःशुल्कमेव उचितम् इति वदति। अस्तु, कुत्र सन्ति जनाः ये गङ्गायां प्रेषितुम् इच्छन्ति? ते धनमपि न इच्छन्ति वा? सर्वे विद्या अथवा लोकहिताय कार्यं निःशुल्कमेव उचितम् इति वदन्ति। ओ, अस्तु अस्तु। सः वदतु महोदय। वृद्धः सः वदति, मम 80 वर्षीयः अस्मि, धनस्य उपयोगम् इदानीं नास्ति इति न भवति मम इति सः वदति। आम् आम्, परन्तु भवती अपि तदेव चिन्तयति वा इति प्रश्नः। अस्तु, अग्रे गच्छामः। अद्यतनं तिथिं स्मरतु इति विष्णुशर्मा वदति। यदि अहं 6 मासाभ्यन्तरे भवतः पुत्रान् नीतिनियुक्तान् न करोमि, तर्हि भवान् मां राज्यात् बहिष्कर्तुं शक्नोति। यथा इच्छति तथा दण्डयितुम् अर्हति। ओह, विस्मितः प्रसन्नः च अभवत्। सः स्वपुत्रान् विष्णुशर्मणे समर्पितवान्। विष्णुशर्मा कतिभिः मासैः राज्ञः पुत्रान् बोधयितुं प्रतिज्ञातवान्? He would make them experts in Niti Shastra. In how many months? कतिभिः मासैः? अस्तु, 6 मासैः। अस्तु, विष्णुशर्मा राजपुत्रान् पञ्चतन्त्रस्य कथाः पाठयितुं प्रारब्धवान्। एतस्मिन् 5 भागाः सन्ति, अतः आगच्छन्तु वयम् एतेषां विषये साक्षात् विष्णुशर्मणः मुखात् एव शृण्मः। पंचतन्त्रे 5 भागाः सन्ति। मित्रभेदः इत्युक्ते लॉस ऑफ फ्रेंड्स, मित्रसम्प्राप्तिः इत्युक्ते विन्निंग ऑफ फ्रेंड्स, काकोलुकीयम् इत्युक्ते ऑफ क्रौस् एंड औल्स्, अपरीक्षितकारकम् इत्युक्ते एफेक्ट्स ऑफ रैश डीड्स, लब्धप्रणाशम् इत्युक्ते लॉस ऑफ गेन्स। किं भवन्तः पंचतन्त्रस्य कथाः श्रोतुं सज्जाः? अहं तु बहु उत्सुकः अस्मि। वस्तुतः काकोलूकीयम् इत्युक्ते शत्रुता संबंधित नीति। किमर्थम् इत्युक्ते काकः उल्लूकः तयोः कृते बहु
शत्रुता भवति सर्वेषां सर्वदा अतः अस्तु एवम् अभवत् पञ्चतन्त्रकथानाम् आरम्भः। अधुना प्रथमकथां प्रति गच्छामः। अहं पुनः लिङ्क् प्रेषयामि, तत्र लाबी मध्ये कृपया गच्छतु। कथा आरम्भं कुर्मः। अधुना पर्यन्तं कथमस्ति अनुभवः? सविता महोदय, काव्या महोदय? सम्यक् अस्ति।